ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदाः। ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदाः। मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे। मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे। त्वत्संस्मृतौ यमभटाभिभवं विहाय। त्वत्संस्मृतौ यमभटाभिभवं विहाय। दीव्यन्ति नन्दनवने सह लोकपालैः। दीव्यन्ति नन्दनवने सह लोकपालैः। ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदाः। मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे। ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदाः। मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे। त्वत्संस्मृतौ यमभटाभिभवं विहाय। दीव्यन्ति नन्दनवने सह लोकपालैः। त्वत्संस्मृतौ यमभटाभिभवं विहाय। दीव्यन्ति नन्दनवने सह लोकपालैः। ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदाः। मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे। त्वत्संस्मृतौ यमभटाभिभवं विहाय। दीव्यन्ति नन्दनवने सह लोकपालैः। हन्तुः पुरामधिगलं परिपीयमानः। हन्तुः पुरामधिगलं परिपीयमानः। क्रूरः कथन्न भविता गरलस्य वेगः। क्रूरः कथन्न भविता गरलस्य वेगः। नाश्वासनाय यदि मातरिदं तवार्धम्। नाश्वासनाय यदि मातरिदं तवार्धम्। देहस्य शश्वदमृताप्लुतशीतलस्य। देहस्य शश्वदमृताप्लुतशीतलस्य। हन्तुः पुरामधिगलं परिपीयमानः। क्रूरः कथन्न भविता गरलस्य वेगः। हन्तुः पुरामधिगलं परिपीयमानः। क्रूरः कथन्न भविता गरलस्य वेगः। नाश्वासनाय यदि मातरिदं तवार्धम्। देहस्य शश्वदमृताप्लुतशीतलस्य। नाश्वासनाय यदि मातरिदं तवार्धम्। देहस्य शश्वदमृताप्लुतशीतलस्य। हन्तुः पुरामधिगलं परिपीयमानः। क्रूरः कथन्न भविता गरलस्य वेगः। नाश्वासनाय यदि मातरिदं तवार्धम्। देहस्य शश्वदमृताप्लुतशीतलस्य।